अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। आईपैक इत्येतस्मिन् अन्वीक्षणप्रकरणे प्रवर्तननिदेशालयस्य याचिकायां कलकत्तोच्चन्यायालये वादश्रवणम् अद्य। याचिकायां ममता बनर्जी इत्येतां विरुध्य सीबीआई इत्येतद्द्वारा अन्वेषणपरा अभियाचना। भारतम् अद्यारभ्य कुर्यात् 28तमस्य कॉमनवेल्थ स्पीकर्स एंड प्रोसाइडिंग ऑफिसर्स कॉन्फ्रेंस इत्येतस्य सम्मेलनस्य आतिथ्यं। लोकतन्त्रम् आर्टिफिशियल इंटेलिजेंस इत्येतं च विषयम् आलक्ष्य भवेत् बृहती चर्चा। 42 देशाः भविष्यन्ति सम्मिलिताः। विदेश मंत्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकायाः समकक्षीयेण मार्को रूबियो इत्येतेन सह कृतवान् संवादम्। रक्षा व्यापार परमाणुऊर्जा विलक्षण खनिजेषु अभवत् चर्चा। मकर संक्रांति पर्व अद्य आचर्यमाणम्। पोंगल माघ बिहु इत्येते पर्वणि अपि देशे अस्ति आचर्यमाणे। नूतन सस्यानां स्वागतपरः सूर्योपासनायाः च दिवसः एषः। भारत न्यूजीलैंड दलयोः मिथः द्वितीया एकदिवसीय स्पर्धा राजकोट नगरे अद्य। स्पर्धात्रयसमन्वितायां श्रृंखलायां भारतम् 1-0 इत्याङ्कान्तरालेन अग्रत्वं भजते। सम्प्रति च वार्ताः विस्तृतीकृताः। आईपैक इत्येतस्य अन्वीक्षणप्रकरणे प्रवर्तननिदेशालयस्य याचिकायां कलकत्तोच्चन्यायालये अद्य भवेत् वादश्रवणम्। याचिकायां प्रवर्तननिदेशालयेन ममता बनर्जी इत्येतां विरुध्य सीबीआई अन्वीक्षणपरं निवेदनं कृतमस्ति। प्रवर्तननिदेशालयेन याचिकायाम् आरोपः ख्यापितः अस्ति यत् पश्चिमबङ्गालराज्यस्य मुख्यमन्त्रिपदासीना ममता बनर्जी इत्यसौ आईपैक प्रमुखस्य प्रतीक जैनस्य कार्यालये आवासे च प्रवर्तमानान्वीक्षणक्रमे अवरोधान् स्थापितवती। वस्तुतः प्रवर्तननिदेशालयस्य सहसान्वीक्षणस्य अनन्तरं राज्ये राजनीतिकसङ्घर्षः कोलाहलः च प्रसृतः अस्ति। भाजपेति दलेन ममता बनर्जी इत्येतस्याः कृत्यम् एतत् भृशं निन्दितमस्ति। अष्टाविंशतितमं CSPOC इति कॉन्फ्रेंस ऑफ स्पीकर्स एंड प्रोसाइडिंग ऑफिसर्स ऑफ द कॉमनवेल्थ इत्येतस्य सम्मेलनस्य अद्यारभ्य दिल्ल्यां समायोजनं क्रियेत। त्रिदिवसीये एतस्मिन् सम्मेलने 60 राष्ट्रमण्डलदेशानाम् अध्यक्षाः पीठासीनाधिकारिणः च भागं ग्रहीष्यन्ति। लोकसभाध्यक्षः ओम बिड़ला इत्येषः अस्य सम्मेलनस्य अध्यक्षः भवेत्। सम्मेलनस्य प्रथमे दिवसे स्थायी समित्याः उपवेशनम् अद्य समाचर्येत। 28तमस्य सम्मेलनस्य अध्यक्षरूपेण ओम बिड़ला इत्यसौ अस्याः स्थायी समित्याः उपवेशनस्य अपि अध्यक्षतां करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी च श्वः संविधानसदनस्य ऐतिहासिके केन्द्रीयसभागारे सम्मेलनस्य उद्घाटनं करिष्यति इति अवधातव्यः विषयः। विदेशमंत्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकायाः समकक्षीयेण मार्को रूबियो इत्येतेन सह संवादं कृतवान्। रक्षा व्यापार परमाणुऊर्जा विलक्षण खनिजेषु तत्र अनयोः नेत्रोः मिथः चर्चा अभवत् इति विशेषः। ऐषमः गणतन्त्रदिवसम् आलक्ष्य एट होम रिसेप्शन इति विशेषभोजार्थं राष्ट्रपतिभवनेन अतिथिभ्यः एकं विशेषं निमन्त्रणपत्रं प्रेषितमस्ति। एतस्य निमन्त्रणपत्रस्य प्रारूपं भारतीयसंस्कृतेः समृद्धेः विविधतायाः च प्रतीकभूतमस्ति। एतस्मिन् हि अष्टलक्ष्मी इति नाम्ना ख्यातानां राज्यानां कुशलेभ्यः कलाकारेभ्यः शिल्पकारेभ्यः च श्रद्धाञ्जलिः अर्पिता अस्ति। एतैः कलाकारैः भारतस्य प्राचीनाः सांस्कृतिकपरम्पराः संरक्षिताः। निमन्त्रणपत्रे प्रयुक्ताः रचनाः कलाकृतयः च भारतस्य उत्तरपूर्ववर्ति क्षेत्रस्य समृद्धकलाः रिक्थानि च सुन्दरतया प्रदर्शयन्ति, या हि आबहोः कालात् परम्परया अनुवर्तमानाः सन्ति इति।
उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः दिल्ली विश्वविद्यालयस्य मद्यमुक्तपरिसर इत्याख्यस्य अभियानस्य उद्घाटनसत्रे सम्मिलितः जातः। कार्यक्रमे असौ उक्तवान् यत् भारतस्य जनबलम् एतस्य विशिष्टा शक्तिः अस्ति। उपराष्ट्रपतिः अकथयत् यत् मादकद्रव्याणां सेवनं युवभ्यः अत्यन्तं हानिकारकमस्ति। विकसितभारतस्य स्वप्नपूर्तये आवश्यकमस्ति यत् युवानः मद्यप्रभावात् मुक्ताः स्युः इति। India is privileged to have a primarily young population. That is the greatest strength of today. The Viksit Bharat is not a dream, but it is going to be a reality. It is because we are having the youth brigade behind us. Substance abuse is not just a personal issue. It is a social challenge, a public health concern, and a threat to our demographic dividend, that is the youth population. So Viksit Bharat cannot be built unless our young brigade is free from the influence of drugs. केंद्रीय मंत्री अश्विनी वैष्णवः संयुक्त राज्य अमेरिका देशे G7 क्रिटिकल मिनरल्स मिनिस्टर्स मीटिंग इत्याख्ये सम्मेलने उपस्थितः जातः। उपवेशने महत्वपूर्ण खनिजानाम् आपूर्ति श्रृंखलां सौविध्ययुतां कर्तुं विमर्शः जातः। कथम् उत्तमगुणवत्तायुतानि खनिजानि सर्वे आप्नुयुः इत्येतस्मिन् सन्दर्भे अपि तत्र चर्चा जाता। सम्मेलनस्य अवधौ अनेके देशाः स्वकीयान् अनुभवान् ख्यापितवन्तः अथ आपूर्ति श्रृंखलां सौविध्ययुतां कर्तुं परामृष्टवन्तः इति। यूएस ट्रेजरी सेक्रेटरी बेसेंट ने कुछ देशों के मंत्रियों को क्रिटिकल मिनरल सप्लाई चेन को कैसे रेजिलिएंट बनाए, कैसे प्रॉपर हाई क्वालिटी का मिनरल सबको मिलता रहे, उस पर एक मीटिंग बुलाई थी, जिसमें कई देशों ने अपने अपने एक्सपीरियंस को शेयर किया, क्या स्टेप्स वो लोग ले रहे हैं रेजिलियंस के लिए, सप्लाई चेन को स्टेबल बनाने के लिए, और विशेषकर एनवायरनमेंट के पॉइंट ऑफ व्यू से क्रिटिकल मिनरल्स को कैसे रिसाइकल करके ज़्यादा से ज़्यादा यूज़ में लिया जा सके, क्वालिटी पे कैसे फोकस हो। बहुत सारे रिसर्च और डेवलपमेंट कई देशों में हो रहे हैं, तो एक साथ शेयर करके सब नॉलेज कैसे इम्प्रूव हो, प्लस इसके लिए क्रिटिकल मिनरल्स के लिए जो फंडिंग है वो फंडिंग कैसे आएगी, इन सब विषयों पे डिस्कशन हुआ। बहुत पॉजिटिव मीटिंग थी। भारतदेशः ऐषमः ब्रिक्स सम्मेलनस्य अध्यक्षतां विधास्यति। एतस्मिन् क्रमे विदेशमन्त्री डॉक्टर एस जयशंकरः ब्रिक्स इति शिखरसम्मेलनार्थम् आधिकारिकप्रतीकचिह्नं वेबपटलं च लोकार्पितवान्। एतत् आयोजनं ब्रिक्स शिखरसम्मेलनस्य सज्जतानाम् औपचारिकारम्भपरः सङ्केतः अस्ति। ब्रिक्स सम्मेलनस्य अध्यक्षतावधौ भारतं बहुपक्षीयसहयोगे विकासे वैश्विक दक्षिण संबद्धेषु विषयेषु विशेषावधानं करिष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् वैश्विक शिखर सम्मेलने एतस्मिन् भारतस्य लक्ष्यं वैश्विक कल्याण संवर्धनम् अस्ति इति। रक्षा प्रमुखः जनरल अनिल चौहान इत्यसौ दिल्ल्याः करियप्पा पथसञ्चलन प्राङ्गणे एनसीसी परेड इत्येतस्य निरीक्षणं कृतवान्। कार्यक्रमे नेशनल कैडेट कोर इत्येतस्य 20,100 प्रशिक्षवः सहभागितां कृतवन्तः। एतस्मिन् अवसरे उत्तराखण्डराज्यस्य घोड़ाखाल स्थितस्य सैन्यविद्यालयस्य छात्राः विशेषवाद्यप्रस्तुतिं कृतवन्तः। अवधानयोग्यमेतत् यत् गणतन्त्रदिवससमारोहार्थं देशस्य विभिन्नभागेभ्यः एनसीसी प्रशिक्षवः दिल्ल्याम् एकत्रिताः सन्ति इति। सेना दिवस पथ संचलनस्य आयोजनं श्वः जयपुरनगरे भविष्यति। इतः पूर्वं दिल्लीस्थिते समरस्मारके रक्षाप्रमुखः जनरल पदासीनः अनिल चौहान इत्यसौ अथ तिसॄणां सेनानां प्रमुखाः हुतिङ्गतेभ्यः वीरेभ्यः श्रद्धाञ्जलिं प्रदत्तवन्तः। अवधातव्यं यत् जयपुरनगरे सेनादिवसपथसञ्चलनक्रमे विभिन्नसैन्यबलानाम् आधुनिकायुधानां च प्रदर्शनं करिष्यते इति। नवदिल्लीस्थेन केन्द्रीय संस्कृत विश्वविद्यालयेन आयुर्वेद शिक्षायाः क्षेत्रे आयुर्वेद गुरुकुल संबद्धता पटलस्य अथ आयुर्वेद गुरुकुलेभ्यः विस्तृत दिङ्निर्देशानाम् औपचारिकः शुभारम्भः कृतः। विश्वविद्यालयस्य सारस्वत सभागृहे
कार्यक्रमः एषः सम्पन्नः जातः। पटलस्य दिङ्निर्देशानां च संयुक्तविमोचनं विश्वविद्यालयस्य कुलपतिः प्रोफेसर् श्रीनिवास वरखेडीवर्यः अथ नेशनल कमीशन फॉर इंडियन सिस्टम ऑफ मेडिसिन इत्येतस्य अध्यक्षा डॉक्टर मनीषा कोठेकर वर्या कृतवन्तौ। केन्द्रीय संस्कृत विश्वविद्यालयः मुख्य संस्थारूपेण एतस्मिन् सन्दर्भे कार्यं करिष्यति। पञ्जीकरणस्य निरीक्षणस्य सम्बद्धतायाः च सम्पूर्णप्रक्रिया पूर्णतया आङ्किकीयरूपेण सङ्कल्पिता अस्ति, येन गुरुकुलाधृतायै आयुर्वेदशिक्षायै सुदृढा राष्ट्रियविनियामकसंरचना प्राप्येत। मुख्यातिथिः डॉक्टर मनीषा कोठेकर इत्येषा स्वीयसम्बोधने उक्तवती यत् अयम् उपक्रमः आयुर्वेदस्य शास्त्रीयप्रामाणिकतायाः वैज्ञानिकदृष्टेः पारदर्शितायाः च नूतनां दिशां दातुं शक्नोति इति। एषः कार्यक्रमः भारतीयतायाः आधुनिकप्रविधेः कौशलविकासस्य तत्त्वज्ञानस्य च समन्वयेन छात्रेभ्यः समग्रशिक्षां प्रददाति। अस्याः व्यवस्थायाः अन्तर्गतं संस्कृतस्य छात्राः अपि आयुर्वेदचिकित्सकाः भवितुमर्हन्ति। केन्द्रीयसंस्कृतविश्वविद्यालयस्य अथ NCISM इत्यस्य च सहयोगेन आरब्धा एषा योजना गुरुकुलाधारित आयुर्वेदशिक्षायै सुदृढं विश्वसनीयम् अथ भविष्योन्मुखं राष्ट्रीयप्रतिरूपं स्थापयिष्यति। सहैव संस्कृतायुर्वेदयोः शास्त्रीयपरम्परां पुनरुज्जीवयितुं वैश्विकस्तरे भारतस्य ज्ञानपरम्परां दृढतया स्थापयिष्यति। कुलपतिः प्रोफेसर श्रीनिवास वरखेडी तत्रैव उक्तवान् यत् आयुर्वेदः न केवलं चिकित्सापद्धतिमात्रम् अपितु संस्कृतग्रन्थेषु निहितः जीवनमार्गः अस्ति इति। 2020-2030 नूतनशिक्षानीतेः अनुरूपम् अयम् उपक्रमः परम्परायाः नवान्वेषणस्य च सन्तुलनस्य प्रबलम् उदाहरणमस्ति। एतस्मिन् कार्यक्रमे अनेके शिक्षाविदः, अधिकारिणः, विशेषज्ञाः च उपस्थिताः आसन्। पश्चिमबङ्गालराज्यस्य दक्षिणवर्तिनि 24 परगना इत्यत्र देशविदेशेभ्यः आगताः लक्षशः श्रद्धालवः गङ्गासागरे आस्थान्विताः सन्तः अवगाहनं कुर्वन्तः सन्ति। अथ कपिलमुनेः आश्रमे पूजानुष्ठानादिकं च कुर्वन्ति। मकरसङ्क्रान्तिपर्वणि मुख्यरूपेण मेलकम् एतत् आयोज्यमानमस्ति। अथ ऐषमः मेलके सार्धैककोट्यधिकाः श्रद्धालवः प्राप्नुयुः इति कथ्यमानमस्ति। देशे अद्य मकरसङ्क्रान्तिपर्व आचर्यमाणमस्ति। एतत् हि भारतीयानां प्रमुखपर्वसु अन्यतमं पर्व भवति। अद्य प्रभृति परमपवित्रस्य उत्तरायणकालस्य आरम्भः जायते। इदं पर्व तिलपर्व इत्याख्येन अपि व्यवह्रियते। तमिलनाडुराज्ये एतत् एव पोङ्गल नाम्ना आचर्यते। सूर्यस्य गतिसम्बद्धम् एतत् पर्व भवति। सूर्यस्य एकराशितः अन्यराशिं प्रति प्रवेशः सङ्क्रमणम् इति उच्यते। सौरमानानुसारं सूर्यस्य मेषादि 12 राशिं प्रति प्रवेशदिनमेव सङ्क्रान्तिदिनं भवति। रवेः सङ्क्रमणं राशौ सङ्क्रान्तिरिति कथ्यते। एतस्मिन् अवसरे स्नानदानतपसां होमादीनां च विशेषफलं भवति। श्रद्धालवः एतस्य महाफलं प्राप्नुवन्ति इति शास्त्रप्रमाणम्। अन्यच्च मकरसङ्क्रान्तेः आरभ्य रात्रिकालस्य अवधिः न्यूनः भवति। एतद्दिने एव स्वर्गस्य द्वारोद्घाटनं क्रियते इति कथनं परम्परया श्रूयते। सूर्यः अद्य दक्षिणतः उत्तरदिशि सञ्चारस्य आरम्भं कुर्यात्। अत एतस्मिन् सङ्क्रमणकाले एव श्रद्धालवः तीर्थेषु पवित्रावगाहनं कुर्वन्ति इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।